सरस्वते पादे भवाजे देवते प्रियं वस्तुदयापसो चोदय प्रेसोन्द्रतानां चेतन्ति सोमते नमः यज्ञं सरस्वते महोत्तारणा सरस्वते प्रचोदयति केतुना धियो पुष्पाभिराजति भगवत्यै श्री महासरस्वत्यै नमः। महाहुतिं समर्पयामि। नमः स्वाहा। ओम क्लीं नमः। ओम क्लीं नमः। ओम क्लीं नमः। ओम अरुणां करुणातरङ्गिताक्षीं मृदुपाशां कुसुमस्फुराणचापहस्तां अलिमादिविरामृतां मयोधैः रहमित्येव विभावये भवानी। हरि ओं नमश्चण्डिकायै। ओम क्लीं त्रिशूलराजा स्वाहा। चंडीकां हतोतो मुंडीकां ताततो हरेषु तैषु धैतेषु धरेषु अंशाः तदातो पराधीनां भूतः संभक्तातुरां देवं सर्वप्रमाणां भूतानां आदेशः स्वाहा। हरिवलै वेता संसुपुरायः तन्मोनां जगद्भूतेन ह्रियन्ते सर्वे विताः तोविदानि पञ्चाशत् असुराणां कुलानि वै शतं कुलानि धर्मां जगद्भूतानि सर्वेषु संवारिताः स्वाहा। एकस्मिन् मन्दरे भूताविनाशाय सुभद्रशां फलायां नरसिंहानां प्रतिबीजबलान्विताः स्वाहा। ब्रह्मेशाय हरिश्चरणां तथैवं फलेर्देवस्कन्ना तद्वते चण्डिकान्वये स्वाहा। यस्य देवस्य वदरूपं यथाभूषणवाहनं तत्सदेवं तत्सत्यैव पुरां युगमालये। ये तो मंदिर में जाना दो बार मंदिर में उठा आयाता पुण्य सती सम्मानि सारधीयते स्वाहा। महेश रूपसारि बात सुरावर धारणी बाहु बजाता तमिलेका भूषणा स्वाहा। तमाली शक्तिहता भीमवाहना भूम कायो जयंतिका विहरते स्वाहा। तथैव तद्दशरी शक्ति दरुरे पैशंतना श्रीकरुणा सार्वभौम भक्ता विपाये।